பாதுகா சகஸ்ரத்தில் முதல் ரெண்டு பத்ததி பார்த்து முடிச்சிட்டோம் இன்றைக்கி மூணாவது பத்ததி மூணாவது பத்ததிலையும் ஏற்கனவே பாதி பார்த்துருக்கோம் மீதி இருக்கக்கூடிய ஸ்லோகங்களை இன்றைக்கி பார்க்கலாம் கேட்டை நட்சத்திரக்காராலும் அரசு வேலைக்காக காத்துன்னு இருக்கிறவாளும் பதவி உயர்வுக்காக காத்துன்னு இருக்கிறவாளும் சொல்லக்கூடிய பத்ததி இந்த பத்ததி கை மேலே பலன் கிடைக்கக்கூடிய பத்ததி பார்க்கலாம் ஸ்ரீமான் வேங்கடநாச்சாரிய கவிதா ஆர்கிக கேசரி வேதாந்தாச்சாரிய வரியோமே சன்னி சதாகிருதி सन्ध श्रीरङ्गथ्वी च शरणत्राणशेखराः जयन्ती भुवनत्राणपदपङ्कजरेणवह परदाय परं नमोऽस्तु तस्मै प्रथमोदाहरणाय भक्तिभाजां यदुपक्यम् अशेषत पृथिव्यां प्रतिदो राघवपादुकाप्रभावक मदिवैरिपरिग्रहेषु नित्यं शमया त्वं मणिपातुके समेत तदपि क्षमसेन किं परेषां त्रिदशातीश्वरशेखरे निवेशम् विधियं प्रति यन्दिरङ्गकर्तुः कतिचित् काञ्चनपादिके शरण्यम् अभयान्वितमग्रिमं करं वा भवति शेखरितं पदाम्बुजं वा परदाश्वसनेषु पादशप्तं वसुधा श्रोत्रसमुद्भवो मुनीन्द्रः पढति त्वयि पादके तदस्त्वं नियतं रामपदादभिन्नभूमा मकुडेषु निविष्य तिक्पदीनाः पदमेव प्रतिपद्य दैत्यगन्धुः परिरक्षसि पादिके पदं त्वं पणिपित्येत करीयसां प्रभावः जगतां पि जगतामपि जगताम रक्षणे त्रयाणाम् अधिकारं मणिपादिके वकन्त्योः उभयोः कोटिलग्नं सरणत्वं त्वम् अवैमिरङ्कर्तुः पदरक्षणि वत्सलानि कामम् रघुवीरस्य पदाम्बुजात् अपि त्वं यदसौ भरदस्त्वयांशवत्वात् न पुनस्तादृशन् तादृशम् अन्वभूत् वियोगम् अभिगम्य मुकुन्दपादिगे त्वाम् अपनीतादभवारणैः शिरोभिः हरिताम्बदयो दुरापमन्यैः रणकच्चायम् भोगम् अपहायसितासितानुपायान् अरविन्दे क्षणपादिगे महेन्दः त्वदद् त्वदन् त्वदन् त्वदत् त्वदनन्यथा पचन्ति वृत्तिं त्वदसाधारणभोगसाभिलाषाः परिणमन्दि नवाविद् नवाविदेर्विपाका इमे रङ्गनरेन्द्रपादिगे त्वाम् उपजातमनुत्तमाङ्गमेषाम् उभयेषामपि चित्रमुत्तमाङ्गम् नव केशवपादिके प्रभावो मम दुष्कर्म च नन्वनन्दसारे नियमेन तदापि पश्चिमस्य प्रथमेनैव पराभवं प्रदीमः अस्त्रभूषणदयैव केवलं तगिलं, विभर्त्य अक्लमेन मणिपादिके त्वया सोऽपि धार्यते रामपादसखर्मचारिणी पादिके निखलपादगच्छितं त्वामशेषजगदामधीश्वरी भावयामि परदादिदेवता षूडाकपालविरिशङ्कदोषा दोषं विमोचयिष्यन्निव विष्णुपत्न्याः कृदादरकेशवपादरक्षे विभक्तिपालेन्दु विभूषणस्त्वां त्वयि त्वयैव नित्यं मणिपादरक्षे राजन्वरे सुष्ठिरियं प्रजानाम् स्त्रीराज्यदोषप्रशमाय नूनं निर्दिश्य सेनाधविशेषणेन पिपर्षि नित्यं मणिपादिके त्वं विश्वं परं ताम निजेन भुम्ना नवानुभावयं भक्तैरजस्रं भवदीं ददानैः परस्य पुंसः पदसन्निकर्षे तुल्याधिकारं मणिपादिके त्वा उत्तं सयन्ति स्वयमुत्तमाङ्गैः शेषा समं शेषकरुत्मदात्याः बुकुन्दपादाम्बुजतारिणी त्वां मोघादनुत्तं सह्यतां जनानां मूर्तिस्थिता तुलिभयो भवन्ति प्रशस्तवर्णा वलयस्तदी वलयेस्तदीयाः भूमिश्रुधिना भुवनस्य धात्री गुणैर् अनन्ता विपुला विभूत्या स्थिरा स्वयं बालयितुं क्षमानग सर्वं सहा शौर्यपदा वणित्वम् स्थैर्यं कुलक्षो निभृतां विदस्ये शेषादयस्त्वां शिरसा वहन्ति पदप्रसूदा परमस्य पुंसः पृथ्वीमहीम्ना मणिपादिके त्वं दैत्यादिपाणां बलिनां किरीडा निक्षेपणं ते यदि नाप्यनन्दन् डङ्गेश पादा नग सोपानतां प्राप्य भवन्त्यमी त्वं शेषोकरुत्मान् मणिपादपीडी त्वं चेदि पादावणि विश्वमान्याः तुल्याधिकार यदि किन्नुसन्दक त्वामेव नित्यं शिरसा वदन्ति परस्य पुंसः परमं पदं तत् पिबर्षि नित्यं मणिपादिके त्वम् अन्यादृशां व्योमसदां पदानिः त्वय्याय दे यदि यदि तं न चित्रं पादौ मुरारे शरणं प्रजानाः दयोस्तदेवासि पदा वणित्वं दाया त्वमनन्य रक्ष सन्दृश्यसे विश्रमभूमिरेखा अन्येषु पद्मा कमलासनाद्यैः अङ्गेषु रङ्गादिपदे श्रिये श्रितेषु पादावणि त्वामधिकम्यजातं पदं मुरारेरधिदैवतं नः क्षणं सरोजे क्षणपादिकेयः कृदागर किं गुरुदे भवत्याः अकिञ्चनस्यापि भवन्ति शीघ्रम् भ्रूकिङ्गराष्टस्य पुरन्दरात्याः अहन्तिये माधवपादये त्वाम् उप्यन्दये ते दिविनि द्विघाधाः हंसेन नित्यं शरदप्रभासाः कैलासगौरेण कगुद्मदाव रुद्रं छिरो देवगणस्य रुद्रगः पद्मासनं सोऽ च पद्मनाभं सत्त्वामानन्दो न पुनस्त्वमन्यं कैश पादावनि ते प्रभावक परस्य तां न प्रतिपादनार्हां वदन्ति विद्या मणिपादिके त्वां यतस्तवैवाधिकमे प्रजानां दूरीभवत्युत्तरपूर्वमंघः धन्यामुन्दस्य पदानुषङ्गात् धनीयतयेण समर्चिता त्वं वासस्तीयो मणिपादरक्षे लक्ष्म्यालकामप्यदरीकरोति पदेन विष्णो किमुदेधरोषां विसृज्य सङ्गं समुपासदे त्वाम् करोषि तान् किं त्वम वेदकामान् कालेन पादावणि सत्यकामान् अभ्यासयोगेन निगृह्यमाणैः अन्धैर्मुखरात्मविदो मनोभिः मादस्त्वया कुब्धपदं प्रभावात् अन्वेषयन्त्यागमिकं निदानं मूर्धना तदानां मणिपादके त्वाम् उत्तं स्थितं वा पुरुषं भवत्य वदन्ति केचित् वयमानमनामघ त्वामेव साक्षात् अधिवदं नः मूर्ता सदा मदस्तात् उपरि च विष्णो पदेन सङ्कटिता अधिवीयसिं विमुक्तेः पदवीम् अवयन् अवयन्ति पादके भवति मूर्ता सदा मदस्तात् उपरि च विष्णो पदेन सङ्कटिता अदवीय सिं विमुक्तेः पदवीम् अवयन्ति பாதுகே பீதிஸ்ரீ பாதுகாச பிராவபத்தி சிம்மாய கவிதாசிம்மா கல்யாணகுணசாலி ஸ்ரீமதே வேதாந்த வெங்கடேசாய் நமக்கு வாதிதிபுரபங்க பஞ்சானன ஸ்ரீமான் சிதம் விஜய்தாம்பி சீரா தூக்கூங்கடமுடிய திருவடிகளே சரணம்